नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यम् नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यम् सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरो अवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः आकाशरात् सुतानाथात्मानं मे सदावतु देवदेवोत्तमोपायात् देहं मे वेङ्कटेश्वरः सर्वत्र सर्वकालेषु मङ्गाम्बाजनिरीश्वरः पालयेन्मां सदा कर्म साफल्यं न प्रयच्छतु ये तद्वज्रकवचमभेद्यं वेङ्कटेशितुः सायं प्रातः पठेन्नित्यं मृत्युं तरति निर्भयः इति मार्कण्डेयकृतं श्रीवेङ्कटेश्वर वज्रकवचस्तोत्रं सम्पूर्णम्।